तत्शब्द पुल्लिंग प्रथमा यह यौ ये द्वितीया यम यौ यान तृतीया येन याभ्याम यैहि चतुर्थी यस्मै याभ्याम एभ्यः पंचमी यस्मात् याभ्याम एभ्यः षष्ठी यस्य ययोः येषाम् सप्तमी यस्मिन् ययोः येषु प्रथमा यह यौ ये द्वितीया यम यौ यान तृतीया येन याभ्याम यैहि चतुर्थी यस्मै याभ्याम एभ्यः पंचमी यस्मात् याभ्याम एभ्यः षष्ठी यस्य ययोः येषाम् सप्तमी अस्मिन् ययोः येषु यह यौ ये यम यौ यान येन याभ्याम यैहि यस्मै याभ्याम एभ्यः यस्मात् आभ्याम एभ्यः यस्य ययोः येषाम् यस्मिन् ययोः येषु यह यौ ये यम यौ यान येन याभ्याम यैहि यस्मै याभ्याम एभ्यः यस्मात् याभ्याम एभ्यः यस्य ययोः येषाम् यस्मिन् ययोः येषु यह यौ ये यम यौ यान येन याभ्याम यैहि यस्मै याभ्याम एभ्यः यस्मात् याभ्याम एभ्यः यस्य ययोः येषाम् यस्मिन् ययोः येषु